ह्रीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं
देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां
वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ
माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं
ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि
स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं
श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं
ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ग्लां वं श्रीवासवी कन्यके माह्यं सर्वसौभाग्यं देहि देहि